ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः पुराणरसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य परमपावनेऽस्मिन् फाल्गुनमासे कृष्णपक्षे पापमोचिन्याम् एकादश्यां गुरुवासरे बुधवासरे एवं च मार्च मासस्य षड्विंशतितमे दिनाङ्के 25-उत्तर-2000तमे वर्षे श्री सोमनाथ संस्कृत विश्वविद्यालयस्य गुणोत्कर्षवर्षेऽस्मिन् आदरणीयानां परमश्रद्धेयानां मान्यानां कुलपतिवर्याणां प्रोफेसर सुकांत कुमार सेनापति महोदयानां प्रेरणया एतस्मिन् वर्षे गुणोत्कर्षवर्षे 18 पुराणानां क्रमेण संस्कृतभाषायां परिचयः प्राप्तव्यः तथा च पुराणानां प्रचारः भवेत् प्रसारः भवेत्। तदर्थम् अयम् एकः नूतनः सङ्कल्पः कृतः। तदनुसन्धाने अद्य अहं भवतां सर्वेषां पुरस्तात् विष्णुपुराणं गृहीत्वा समुपस्थितोऽस्मि। अत्र 18 पुराणेषु एतस्य विष्णुपुराणस्य गणना तृतीये स्थाने भवति। उत्कृष्टमिदं पुराणम्। एतस्य स्थानमपि महत्त्वपूर्णं। भवतु सर्वाण्यपि पुराणानि वेदव्यासस्यैव सन्ति, अपि तु अत्र विष्णुपुराणे तादृशं कथ्यते यदत्र वक्तारूपेण पराशरः अस्ति, श्रोतृरूपेण वा वक्तृरूपेण पराशरः, श्रोतृरूपेण तत्र मैत्रेयः अस्ति। अतः एतस्य महापुराणस्य रचयिता श्रीपराशरोऽस्ति। पुराणशब्दस्य विविधाः अर्थाः भवन्ति, पुराणशब्दस्य व्युत्पत्तयः भवन्ति, किन्तु पूर्वभूमिकायाम् अहं तत्र न गच्छामि। कारणं पूर्वाचार्यैः एतस्मिन् विषये किमपि उक्तं कथितं स्यात्। तथापि पुरातनमपि नवम् इति पुराणम् इति एकया व्युत्पत्त्या प्राचीनानि पुराणानि सन्ति, किन्तु विश्वसंस्कृतेः इतिहासः वर्तते। सर्वेषु पुराणेषु ज्ञानमस्ति, तद्वद्विज्ञानमप्यस्ति। वेदव्यासस्य इयं वाणी वर्तते। व्यासः चिरञ्जीवी अस्ति, अतः वेदव्यासस्य गणना चिरञ्जीवीषु भवति।
अर्थात अद्यापि वेदव्यासः वर्तते, सदेहेन कुत्र अस्ति इति वयं ज्ञातुं न प्रभवामः, किन्तु व्यासस्य पुराणानि अस्माकं पुरस्तात् स्थितानि सन्ति इति कृत्वा व्यासः अस्माकं सन्मुखे एव अस्ति इति वक्तुं शक्यते। तर्हि एतस्मिन् पुराणे भूगोलं, खगोलं, ज्योतिषं, कर्मकाण्डं, राजवंशः, श्रीकृष्णचरित्रं, विद्याः सर्वेपि विषयाः गुम्फिताः सन्ति। भक्तिज्ञानवैराग्याणां प्रवाहः अत्र प्रवहति। एकमपि पुराणं तादृशं नास्ति यस्मिन् पुराणे चत्वारः पुरुषार्थाः न स्युः। धर्मार्थकाममोक्षाणां सर्वेषामपि पुरुषार्थानाम् अत्र निरूपणं पुराणेषु महापुराणेषु कृतं वर्तते। यः वक्ता अत्र यस्य पुराणस्य गुणगानं कर्तुम् आगच्छति सः तथैव वदेत् यत् इदं पुराणं सर्वोत्कृष्टमस्ति। कारणं यस्मिन् समये अस्माभिः यत् पुराणं पठ्यते श्रूयते तस्मिन् समये तत् पुराणमेव सर्वोत्कृष्टमस्ति इति प्रतीयते। तत्र अतिशयोक्तिः नास्ति, समर्पणमस्ति। यत् पुराणं पठ्यते तत् पुराणं प्रति अस्माकं समर्पणं भवेत् इति कृत्वा वेदव्यासेन एतद् लिखितं स्यात्, पराशरेण एतद् उक्तं स्यात्। एवं च पुराणानाम् आविर्भावकालविषयेपि कल्पे कल्पे सृजत् प्रभुः इति प्रसिद्धं वाक्यं वर्तते। अतः विविधेषु कालेषु विविधानि पुराणानि रचितानि सन्ति। तर्हि एतस्य नाम विष्णुपुराणस्य यदा रचना जाता तस्मिन् समये विष्णोः प्राधान्यं माहात्म्यं स्यात् इति तत्कालीना स्थितिः एव प्रमाणरूपा स्यात्। अतः अत्र हरिहरयोः ऐक्यं दृश्यते। कुत्र ऐक्यं दृश्यते चेदुक्तं श्रीकृष्णबाणासुरसङ्ग्रामे एतयोः ऐक्यं निर्दिष्टं वर्तते। प्रश्नः भवति यत् विष्णुमहापुराणे विष्णोः एव माहात्म्यं भवति, किन्तु तयोर्द्वयोर्मध्ये भेदः नास्ति इति पुराणानाम् एकं प्रसिद्धं मतं कथनं च वर्तते। शिवस्य हृदयं विष्णुः, विष्णोश्च हृदयं शिवः इति एतस्य पुराणस्य अध्ययनावसरे पठनावसरे अस्माभिः दृढतया ज्ञातुं शक्यते। अत्र पराशरमुनिना एव एतस्य पुराणस्य प्रारम्भः कृतः अस्ति। तत् प्रमाणं दातुं विष्णुमहापुराणस्य प्रथमं पद्यमस्ति। ओं पराशरमुनिवरं कृतपौर्वान्निकक्रियं मैत्रेयः परिपप्रच्छ प्रणिपत्याभिवाद्य च। कस्यापि पुराणस्य प्रारम्भः प्रणामेन भवति, अभिवादनेन भवति। यदा कश्चिद् वक्ता वक्तुं समायाति तत्पूर्वं श्रोतारः समायान्ति। एवं च तेषां हृदि यदि प्रश्नाः भवन्ति, जिज्ञासाः भवन्ति, तान् प्रश्नान् ताः जिज्ञासाः अत्र ते उपस्थापयन्ति। पश्चात् कश्चिद् वक्ता, समर्थवक्ता, पुराणवेत्ता तस्मिन् विषये तद्विषयनिरूपणं प्रतिपादनं करोति। कारणं वक्ता संशयच्छेत्ता अस्ति। तर्हि अत्र मैत्रेयः परिपप्रच्छ इति प्रथमेन श्लोकेन ज्ञातुं शक्यते। यदत्र मैत्रेयः पृच्छति इति कृत्वा सः श्रोतृरूपेण विराजमानः वर्तते। एवं च पराशरं मुनिवरं प्रणिपत्य अभिवाद्य परिपप्रच्छ इति उक्तम्। अर्थात् तत्र पराशरमुनिः अस्ति, प्रणिपत्य वदति, प्रणामपुरस्सरं वदति, अभिवादनपूर्वकं वदति। एवं च एतस्यैव विष्णुमहापुराणस्य यः प्रथमश्लोकः अस्माभिः श्रुतः प्रणिपत्याभिवाद्य च, तद्वद् विष्णुमहापुराणस्य अन्तिमः श्लोकः अस्ति। अर्थात् सम्पूर्णस्य महापुराणस्य अन्तिमः श्लोकः। इति विविधमजस्य यस्य रूपं प्रकृतिपरात्ममयं सनातनस्य प्रदिशतु भगवान् शेषुंसां हरिरपजन्मजरादिकां ससिद्धम्। एवं प्रकारेण अनुष्टुप् छन्दसा एतस्य महापुराणस्य प्रारम्भः, पुष्पिताग्रा छन्दसा एतस्य महापुराणस्य परिसमाप्तिः वर्तते। पुनश्च भगवतः श्रीकृष्णस्य भगवन्तं शङ्करं प्रति कीदृशम् ऐक्यमस्ति तस्मिन् विषये अत्र प्रोक्तं। त्वया यदभयं दत्तं
यद्दत्तमखिलं मया मत्तोऽपि भिन्नमात्मानं द्रष्टुमर्हसि शङ्कर। अनेन स्पष्टता भवति यद् भगवान् कृष्णः भगवता शङ्करेण सह वार्तालापं कृत्वा निवेदयति। योऽहं सत्त्वं जगच्चेदं सदेवासुरभानुमन् मत्तो नान्यदशेषं यत् तत्त्वं ज्ञातुमिहार्हसि। अविद्यामोहितात्मानः पुरुषा भिन्नदर्शिनः वदन्ति भेदं पश्यन्ति यावयोरन्तरं हर। आवयोः अंतरम हर अर्थात संबोधन एक वचनम। हे हर, जनाः आवयोः अंतरम पश्यन्ति किंतु वास्तविक रूपेण अस्मासु अंतरम नास्ति। अंतरम नास्ति किंतु परस्परम एकस्मिन् एकः अन्यस्य अंतरे अस्ति, अर्थात अंतःकरणे अस्ति। अंतरम नास्ति। विष्णु महापुराणे विविधाः टीकाः समुपलभ्यन्ते। तत्र संस्कृते विष्णुचिति इति एका टीका अस्ति। श्रीधरी टीका यथा भागवते अस्ति तद्वद् विष्णुमहापुराणेपि श्रीधरी टीका वर्तते। तत्र द्वे टीके स्तः। वेंकटेश्वर स्टीम प्रेसतः मुम्बईतः प्रकाशिता इयम् एका टीका, एवं च संस्कृते विष्णुचिति इति एका टीका, द्वे टीके ततः प्रकाशिते स्तः। देवी भागवतानुसारं विष्णुमहापुराणं नवमं महापुराणं वर्तते। श्लोकसंख्यया अत्र 23,000 सन्ति। अत्र श्लोकाः 23,000 सन्ति। वाराहकल्पवृत्तान्तमधिकृत्य पराशरः यत्प्राह धर्मानखिलान् तदुक्तं वैष्णवं विदुः 23,000 तत्प्रमाणं विदुर्बुधः। अर्थात विष्णुपुराणे 23,000 श्लोकाः सन्ति। शक्तेः पुत्रेण पराशरमुनिना मैत्रेयं प्रति यदा वक्तुम् आरम्भः कृतः तस्मिन् समये पराशरमुनिः अपि वदति। वक्तुः कीदृशः भावः भवति श्रोतारं प्रति वा श्रोतॄन् प्रति, तद्वत् श्रोतॄणामपि कीदृशः भावः भवति वक्तारं प्रति। पुराणस्य भाषाशैली बहु उत्कृष्टा भवति, भावपूर्णा भवति, भावसहिता भवति, स्निग्धा भवति, रस्या भवति। शृणुवत्स प्रवक्ष्यामि। अहम् एतस्मात् कारणात् कथयामि। अत्र पराशरमुनिः मैत्रेयं दृष्ट्वा यदा वक्तुं प्रवृत्तः भवति तस्मिन् समये वत्स इति सम्बोधनं करोति। यत्र अधिकः स्नेहभावः भवति तत्र एतादृशं सम्बोधनम् आगच्छति। अतः शृणुवत्स प्रवक्ष्यामि पुराणं वैष्णवं महत् 23,000 सर्वपातकनाशनं यत्रादिभागे निर्दिष्टा षडंशा शक्तिजेनः मैत्रेयामादिमे तत्र पुराणस्यावतारिका। तर्हि एतस्य विष्णुमहापुराणस्य 23,000 परिमिताः तत्र श्लोकाः सन्ति इति तु अस्माभिः ज्ञातं। किन्तु एतस्य महापुराणस्य द्वौ भागौ स्तः। एकः भागः अस्ति पूर्वभागः, द्वितीयः भागः अस्ति उत्तरभागः। पूर्वभागे षडंशाः सन्ति, सः भागः इदानीं मिलति। उत्तरभागे कति अंशाः सन्ति, कियन्तः श्लोकाः सन्ति इत्यस्मिन् सन्दर्भे विविधानि मतानि सन्ति। यदि पूर्वभागवत् एव उत्तरभागनाम्ना यदि संशोधनं क्रियते चेत् उत्तरभागः न लभ्यते। किन्तु केचन विद्वांसः कथयन्ति यत् विष्णुधर्मोत्तरपुराणम् एव विष्णुमहापुराणस्य उत्तरभागोऽस्ति। अतः अनेन एकं समाधानं प्राप्यते यत् उत्तरभागः न लभ्यते, किन्तु विष्णुधर्मोत्तरपुराणमेव विष्णुपुराणस्य उत्तरभागः अस्ति। विष्णुपुराणे यः पूर्वभागः इदानीं सहजतया सम्प्राप्यते तत्र षडंशाः सन्ति। यथा श्रीमद्भागवत महापुराणे 12 स्कन्धाः सन्ति। अत्र प्रकरणविभाजनं केन प्रकारेण कृतमस्ति तदहमत्र संक्षेपेण एतस्य महापुराणस्य स्थूलपरिचयरूपेण किञ्चित् प्रतिपादयामि। तर्हि अत्र विष्णुपुराणे प्रथमे अंशे 22 अध्यायाः सन्ति, द्वितीये अंशे 16 अध्यायाः सन्ति, तृतीये अंशे 18 अध्यायाः सन्ति, चतुर्थे अंशे 24 अध्यायाः सन्ति, पंचमे अंशे 37 अध्यायाः सन्ति, षष्ठे अंशे 8 अध्यायाः सन्ति।
आहत्य अत्र 160 अध्यायाः सन्ति। तर्हि अध्यायदृष्ट्या, श्लोकदृष्ट्या, अंशदृष्ट्या अयं स्थूलपरिचयः वर्तते एतस्य महापुराणस्य। अत्र विविधाः विषयाः सन्ति। एतेषु विषयेषु यः कोऽपि पुराणस्य कदाचित् वक्ता भवति, यः कोऽपि विषयः भवति, किन्तु तत्र विषयाङ्गत्वेन अन्ये बहवः विषयाः भवन्ति। तर्हि अत्र विषयेषु विष्णुमहापुराणे के विषयाः सन्ति, कति विषयाः सन्ति, तत् अस्माभिः अत्र संक्षेपेण समासपद्धत्या ज्ञातुम् आयासः क्रियते। तर्हि अत्र एकं तु सृष्टिप्रकरणमस्ति। प्रायः एकमपि पुराणं तादृशं नास्ति यस्मिन् पुराणे सृष्टिप्रक्रिया न स्यात्। नवधा सृष्टिः भवतु वा दशधा सृष्टिः भवतु, सृष्टिप्रकरणं भवत्येव। कारणं पुराणस्य यल्लक्षणं वर्तते तत्र उक्तं वर्तते। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। तर्हि पुराणस्य यल्लक्षणं प्रदत्तं वर्तते मत्स्यपुराणे, देवी भागवते, विविधेषु पुराणेषु यथा एतल्लक्षणं निगदितमस्ति तद्वत् अत्र सर्गश्च प्रतिसर्गश्च इत्यत्र प्रथमः एव विषयः। वस्तुतः सर्वेषामपि पुराणानां प्रतिपाद्यविषयरूपेण एव लक्षणरूपोऽयम् अयं श्लोकः तत्र सर्वमपि निगदति, कथयति। किन्तु विष्णुपुराणेपि एतस्य श्लोकस्य अनुसरणं भवति। अर्थात् अत्र सृष्टिप्रक्रिया वर्तते। सृष्टेः संरचनाविषये एकः महत्त्वपूर्णः भागः विष्णुमहापुराणे प्रदत्तः वर्तते। भूगोलस्य वर्णनं न स्यात्, खगोलस्य वर्णनं न स्यात्, एतादृशमपि भवितुं नार्हति। एकमपि पुराणं तादृशं नास्ति यस्मिन् पुराणे खगोलभूगोलविषये चर्चा न स्यात्। अर्थात् परमात्मना स्वनिर्मितस्य जगतः परिचयः प्रदीयते। यद् मया निर्मितं जगत् कीदृशमस्ति, तस्य भूभागः कीदृशः वर्तते, कियान् वर्तते, कति समुद्राः, कति पर्वताः, आकाशमण्डलं कियद् व्याप्तमस्ति, तारकाः कति, नक्षत्राणि कति, सूर्याः कति सन्ति, चन्द्रमसः स्थितिः कुत्र वर्तते, एतत् सर्वं ज्योतिषशास्त्रमपि आगच्छति अत्र। अर्थात् पुराणेषु कः विषयः तादृशः अस्ति यः विषयः पुराणेषु न स्यात्। अर्थात् सर्वेपि विषयाः अत्र निरूपिताः सन्ति। आश्रमाणां वर्णनमपि पुराणेषु एकः प्रतिपाद्यविषयः भवति, वर्तते। चत्वारः आश्रमाः सन्ति। आश्रमसंस्कृतिः वर्तते। भारतीयपरम्परायां वर्णाश्रमव्यवस्था प्रदत्ता वर्तते। गुणकर्मानुरूपा इयं परम्परा वर्तते। भगवता श्रीकृष्णेन यथा भगवद्गीतायाम् उक्तं, चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। तर्हि एकमपि पुराणं तादृशं नास्ति यत्र वर्णाश्रमव्यवस्था न स्यात्। वंशवर्णनम् आगच्छति चेत् तत्र देवानां, ऋषीणां, मनोः वंशः, कारणं पुराणस्य लक्षणे एव आगच्छति, वंशानुचरितं चैव। तर्हि तस्मिन् वंशे कानि उत्तमानि चरित्राणि जातानि, यैः चरित्रैः बहु योगदानं दत्तं स्यात्, भारतवर्षस्य उत्कर्षः कृतः स्यात्, सनातनसंस्कृतिः सुरक्षिता स्यात्, एवं च अयं प्रवाहः प्रवाहितः एव भवेत्, समाजः आदर्शः भवेत्, उत्तमाः नागरिकाः स्युः, पर्यावरणं सुरक्षितं भवेत्, सर्वेपि जीवाः जीवितुम् अर्हाः सन्ति, अतः दयाभावः भवेत्, करुणा भवेत्, आर्द्रता भवेत्, ऋजुता भवेत्, सरलता भवेत्, कुटिलता न स्यात्, सत्याचरणं भवेत्। सर्वेपि सिद्धान्ताः कथामाध्यमेन अत्र निरूपिताः भवन्ति। यथा वेदेषु उपनिषत्सु एकं वाक्यम् आगच्छति, सत्यं वद। एतस्यैव सत्यं वद इति वाक्यस्य विस्तारः स्कन्दपुराणे रेवाखण्डे अस्माभिः विचार्यते चेत् सत्यनारायणस्य व्रतकथा अर्थात् किं? तर्हि 5 अध्यायाः स्कन्दपुराणस्य रेवाखण्डस्य सत्यनारायणव्रतकथायाः 5 अध्यायाः अर्थात् सत्यं वद इत्यस्य विस्तारः। तद्वत् सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात् एष धर्मसनातनः इति स्मृतिवचनं, वेदवचनं किञ्चित् विस्तारयति।
किन्तु स्मृतेः यद्वचनमस्ति तद्वचनं पुनः कथामाध्यमेन विस्तारयति। विष्णुमहापुराणेपि सत्यस्य महिमा गीतः वर्तते। अतः अत्र श्रीकृष्णस्यापि परमं पावनं चरित्रं भगवता वेदव्यासेन पराशरेण मैत्रेयाग्रे एतत् चरित्रं विस्तारितं वर्तते। कलियुगस्य धर्माः अत्र निर्दिष्टाः सन्ति। विचारयन्तु, यस्मिन् समये विष्णुमहापुराणस्य रचना जाता तस्मिन् समयेपि कलियुगे कीदृशं वातावरणं भविष्यति, कीदृशाः जनाः भविष्यन्ति, परस्परं सर्वेषां व्यवहारः कीदृशः भविष्यति, मनुष्यस्य आयुः कियत्, एवं च सर्वमपि तत्र कलियुगधर्मरूपेण सर्वं निरूपितं वर्तते। पापपुण्ययोः चर्चा सर्वेषु पुराणेषु भवति, किन्तु तत्र यदि मनुष्यः विचारयति यद् मया एतद् पापम् आचरितम्, एतद् मया न करणीयमासीत् किन्तु कृतं चेत् शास्त्राणि कथयन्ति यदि अनायासेन तत् पापं जातं चेत् प्रायश्चित्तरूपेणापि शास्त्राणि मार्गदर्शनं कुर्वन्ति, पुराणानि मार्गदर्शनं कुर्वन्ति इति कृत्वा पुराणानाम् एकः प्रतिपाद्यविषयः भवति प्रायश्चित्ताध्यायः। यथा याज्ञवल्क्यस्मृतौ अपि प्रायश्चित्ताध्यायः वर्तते, तद्वदत्र विष्णुपुराणेपि प्रायश्चित्तविषये उक्तं वर्तते। अष्टादशपुराणानां गणना गुणविभागशः भवति, अर्थात् कानिचित् पुराणानि सात्विकानि सन्ति, कानिचित् पुराणानि राजसिकपुराणानि सन्ति इति परिगणना भवति। तद्वत् तामसिपुराणानि अपि सन्ति। तत्र विष्णुमहापुराणस्य गणना सात्विकपुराणेषु भवति। एवं च अत्र विष्णोरुपासनायाः उत्कृष्टं वर्णनमत्र वर्तते। एतस्य महापुराणस्य प्रतिपाद्य मुख्यविषयः यदि कश्चित् पृच्छति यदि एतस्य महापुराणस्य मुख्यविषयः कः, तर्हि विष्णोः उपासना कथं कर्तव्या, अर्थात् वैष्णवानां धनं। यथा श्रीमद्भागवतं तद्वत् विष्णुपुराणमपि। अत्र विष्णुमहापुराणस्य महिमा गीतः वर्तते। भारते भगवद्गीता धर्मशास्त्रेषु मानवः, वेदेषु पौरुषं सूक्तं, पुराणेषु च वैष्णवम्। महाभारते विविधाः गीताः सन्ति, तत्र भगवद्गीतायाः यादृशं महत्त्वं वर्तते। धर्मशास्त्राणि सन्ति, अर्थात् स्मृतयः सन्ति, तासु सर्वासु स्मृतिषु मनुस्मृतेः माहात्म्यमस्ति। वेदेषु विविधानि सूक्तानि सन्ति, किन्तु तेषु सर्वेषु सूक्तेषु पुरुषसूक्तस्य महत्त्वम् अस्ति। तद्वद् विविधानि पुराणानि सन्ति, तेषु महापुराणेषु पुराणेषु वा वैष्णवम् अर्थात् विष्णुपुराणस्य माहात्म्यं सर्वाधिकं प्रतिपादितं वर्तते। अत्र विष्णुमहापुराणे ये केचन विषयाः गुम्फिताः सन्ति, तत्र प्रधानतः सर्गश्च प्रतिसर्गश्च इति पञ्चविषयाणां निरूपणं तु अत्र आगच्छत्येव, किन्तु अन्येपि उपविषयाः अपि बहवः भवन्ति। इति कृत्वा वर्तमानकालेपि पुराणानि प्रस्तुतानि सन्ति। वर्तमानकालेपि समाजः किमर्थं पुराणानाम् आदरं करोति, तस्य इदमेव कारणं। भूतकाले रचितानि पुराणानि भविष्यत्कालेपि उपयुक्तानि सन्ति इति कृत्वा वर्तमाने तु तेषाम् आवश्यकता भवत्येव, तत्र नास्ति कश्चित् शङ्काकलङ्कावकाशः। तर्हि विश्वोत्पत्तिविषये मैत्रेयमुनिः पृच्छति। प्रारम्भः कुतः भवति? पुराणस्य इदम् एकं वैशिष्ट्यं मया पठितं वर्तते, मम अनुभवे अस्ति। येषां पुराणानां संसर्गः कृतः, यानि पुराणानि श्रुतानि, तत्र प्रायः आदौ सृष्टिवर्णनम् आगच्छति। कारणं समष्टेः व्यष्टिं प्रति अर्थात् ब्रह्माण्डात् पिण्डं प्रति आगन्तव्यमस्ति। आदौ अस्माकं दृष्टिः बाह्यजगति भवति, शनैः शनैः पुराणानि पठित्वा अस्माकं दृष्टिः आभ्यन्तरिता भवति, अर्थात् मम केन्द्रस्थाने अहमेव अस्मि। कारणम् अस्माकं सर्वेषामपि केन्द्रस्थानं परमात्मा अस्ति, किन्तु परमात्मनः निरूपणं कुर्वन्ति पुराणानि। अतः आदौ सृष्टिविषयकः प्रश्नः भवति। श्रीमद्भागवत महापुराणेपि राजा परीक्षित् सृष्टिविषये आदौ पृच्छति, पश्चात् शनैः शनैः स्वात्मानं प्रति आगच्छति। अत्रापि तथैव अस्ति। पराशरमुनिं प्रति प्रश्नं करोति मैत्रेयमुनिः, जिज्ञासा वर्तते विश्वोत्पत्तिविषये। अपि च तत्रैव वसिष्ठ पौत्र शक्तिनन्दन पराशरद्वारा वसिष्ठं प्रति पृष्ठस्यापि निर्देशोऽस्ति। अर्थात् अत्र अपरः अपि एकः वक्ता अस्ति, कदाचित् वसिष्ठः, अपरः अपि कश्चित् एकः श्रोता अस्ति। एवं प्रकारेणापि एकम् अनुमानं क्रियते, किन्तु अत्र तर्कस्य आवश्यकता नास्ति, श्रद्धायाः आवश्यकता वर्तते। केन उक्तं तद् महत्त्वपूर्णं नास्ति, किम् उक्तं तद् महत्त्वपूर्णम् अस्ति। पराशरेण उक्तं वा व्यासेन उक्तं, वसिष्ठेन उक्तं वा सूतपुराणिना उक्तं, किन्तु यद् उक्तं तद् ज्ञानम् अस्माकं लाभाय वर्तते।
अतः एतस्य ज्ञानस्य अस्माभिः लाभः स्वीकर्तव्यः इति अत्र कथनस्य तात्पर्यम्। अत्र वायु ब्रह्म मत्स्यपुराणानापेक्षया मौलिकी महत्त्वपूर्णा च सामग्री अत्र संकलिता विद्यते। वायुपुराणेपि विविधाः विषयाः सन्ति, ब्रह्मपुराणेपि विविधाः विषयाः सन्ति, मत्स्यपुराणेपि वर्तते, तद्वद् विष्णुपुराणेपि अस्ति। अतः भगवतः लीलावताराणां चरित्रं प्रायः आगच्छति। अत्र भगवतः सम्बद्धाः केचन विषयाः भवन्ति। तर्हि ते विषयाः के सन्ति? तर्हि भगवतः नाम, भगवतः रूपं, भगवतः लीला, भगवतः धाम, एते सर्वेपि विषयाः महत्त्वपूर्णाः सन्ति। कारणं सर्वाण्यपि पुराणानि पठित्वा अन्ते तु किं कर्तव्यमस्ति? तर्हि अस्माभिः भगवद्भजनं कर्तव्यमिति पुराणानाम् एकः सारः वर्तते। यथा समासभाषया उक्तं यद् 18 पुराणानां व्याख्यानं देयमस्ति चेदपि अर्धेन श्लोकेन दातुं शक्यते। 18 पुराणेषु व्यासस्य वचनद्वयं परोपकार पुण्याय पापाय परपीडनं सर्वाण्यपि पुराणानि आगतानि चेदत्र विष्णुपुराणमपि आगतं स्यात्, किन्तु परोपकारः कर्तव्यः। कारणं पुण्याय वर्तते परोपकारः, एवं च परपीडनं पापाय अस्ति इति सारः प्रदत्तः। तद्वत् 18 पुराणानां ये केचन प्रतिपाद्यविषयाः सन्ति तेषु सर्वेषु विषयेषु सर्वेषामपि विषयाणां चर्चां कृत्वा कृत्वा यदा अन्ते नारदः पृष्टः, केनचित् नारदः पृष्टः, हे नारदमुने 18 पुराणानां कः सारः? तस्मिन् समये देवर्षि नारदः कथयति, पुराणस्यैव इदं वचनं वर्तते, अस्माकमपि इदम् अन्तिमं परमं चरमं लक्ष्यमस्ति इति कृत्वा अत्र निरूपयामि, प्रतिपादयामि। आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायणो हरिः ज्ञेयो नारायणो हरिः। अस्माकं जिह्वायां भगवतः नाम भवेत्, तदर्थमेव इयं यात्रा अस्ति पुराणानां, तदेव एकं कार्यं वर्तते। अत्र विष्णुमहापुराणे ध्रुवचरित्रमप्यस्ति, प्रह्लादोऽप्यस्ति, सगरस्य कथा, भगीरथस्य कथा, नहुषस्य कथा, ययातेः चरित्रं, जमदग्निः अस्ति, विश्वामित्रः, वसुदेवः, वासुदेवः, केशिध्वजः, एते सर्वेपि सन्ति। किन्तु एतेषां सर्वेषां पात्राणां समाजं प्रति किमपि योगदानमस्ति इति कृत्वा एतेषां कथा वर्तते। अस्माभिः विचार्यते प्रह्लादस्तु सर्वत्र आगच्छति, ध्रुवः सर्वत्र आगच्छति, परमार्थं वा पारमार्थिकं कार्यं किमपि कृतमस्ति इति कृत्वा तेषां गुणगानम् अस्माभिः क्रियते। अतः मानवाय इयं प्रेरणा अस्ति यत् भवन्तोपि समाजं प्रति कल्याणपूर्णां दृष्टिं धारयित्वा प्रवृत्ताः यदि भवन्तः भविष्यन्ति चेत् भवतामपि जनाः स्मरणं करिष्यन्ति। किन्तु अस्माकं जीवनं परोपकाराय भवतु। नदीनां महिमा वर्णितः, पर्वतानाम् अर्थात् द्वीपानां महिमा वर्णितः, वृक्षस्य महिमा कस्मिन् पुराणे नास्ति, अर्थात् पर्यावरणरक्षणोपायाः अपि पुराणेषु प्रचुरमात्रायां समुपलभ्यन्ते। तत्र विष्णुपुराणमपि एकं स्थानं, विशिष्टं स्थानम् आदधाति, अर्थात् धारयति। एवमेव विष्णुमहापुराणे केचन प्रसिद्धाः श्लोकाः सन्ति। तान् श्लोकान् स्मृत्वा अस्माभिः एतस्य विषयस्य उपसंहारः कर्तव्यः भवति। कारणं 37,000 श्लोकाः सन्ति। एकैकस्य अंशस्य यदि सारः उच्यते चेदपि अधिकः कालः गच्छति। किन्तु अत्र परिचयपूर्वकम् अत्र श्रवणमात्रेण, परिचयश्रवणमात्रेण एतस्मिन् पुराणे अस्माकं गतिः, प्रीतिः, मतिः च भवेत्। तदर्थम् अत्र एकः नम्र आयासः कृतः भवतु। कदाचित् अत्रापि त्रुटयः स्युः, किन्तु व्यासस्य, पराशरस्य एकं वचनमस्ति, यदि किमपि ग्रहीतव्यमस्ति, स्वीकर्तव्यमस्ति चेत् अस्माभिः गुणाः ग्राह्याः, दोषाः न ग्राह्याः। अयमपि एकः विषयः वर्तते। यैः महानुभावैः गुणाः प्रतिपादिताः वा ये महानुभावाः गुणपूर्णाः आसन् तेषामेव पवित्राणि चरित्राणि अत्र निरूपितानि सन्ति। तर्हि विष्णुपुराणे तादृशाः के प्रसिद्धाः श्लोकाः सन्ति, बहवः श्लोकाः अत्र चिताः सन्ति। किन्तु अत्र स्थालिपुलाकन्यायेन कतिपयश्लोकानां परिचयः अत्र अस्माभिः प्रदीयते। प्रधानपुरुषव्यक्तकालानां परमं हि यत् पश्यन्ति सूरयः शुद्धं तद्विष्णोः परमं पदं विष्णोर्यत् परमं पदं। विष्णुपुराणस्य मया यावान् अभ्यासः कृतः इदं पदं तत्र बहुषु श्लोकेषु आगच्छति। तद्विष्णोः परमं पदं विष्णोर्यत् परमं पदम् इति अन्तिमं चरणं भवति। तादृशाः बहवः श्लोकाः अत्र निरूपिताः सन्ति।
सृष्टिस्थित्यन्तकरणीं ब्रह्मविष्णुशिवात्मिकां ससंज्ञां याति भगवान् एक एव जनार्दनः। बहु महत्वपूर्ण अयं श्लोकः। कस्य श्लोकस्य विवेचनं कर्तव्यं? किन्तु भगवान् एकः अस्ति, सः कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः अस्ति इत्यस्यैव निरूपणाय इमानि पुराणानि सन्ति। एवं च प्रसिद्धः श्लोकः विष्णुपुराणस्य, यः श्लोकः अस्माभिः अवश्यमेव स्मर्तव्यः भवति। गत्वा गत्वा निवर्तन्ते सूर्यचन्द्रादयो ग्रहाः अद्यापि न निवर्तन्ते द्वादशाक्षरचिन्तकाः। द्वादशाक्षरमन्त्रस्य यदि जपः क्रियते चेदस्माकं पुनरावृत्तिः पुनः आगमनं भूतले न भवति। तद् दृढं कर्तुं पुराणस्य इदं वचनं वर्तते। गत्वा गत्वा निवर्तन्ते सूर्यचन्द्रादयग्रहाः। सूर्यः गच्छति चेत् पुनः आगच्छति, चन्द्रः गच्छति पुनः आगच्छति, अन्येपि ग्रहाः समये समये स्थानपरिवर्तनं कुर्वन्ति। किन्तु एकवारं यदि श्रद्धया भावपूर्णेन चेतसा कश्चित् जनः कश्चित् जीवः भगवतः स्मरणं करोति चेत् सः पुनः प्रतिनागच्छति, अर्थात् पुनः अत्र नायाति। एतस्मिन् भूतले पुनः तस्य आगमनं नास्ति, अर्थात् मुक्तिः। मन्त्रजापेन मुक्तिः इति अत्र कथनस्य तात्पर्यं। यः कारणं च कार्यं च कारणस्यापि कारणं कार्यस्यापि च यः कार्यं प्रसीदतु स नो हरिः। कार्यकारणयोः नित्यसम्बन्धः अस्ति। तस्मिन् समये कार्यमपि परमात्मा कारणमपि परमात्मा। तर्हि उपनिषदः ये सिद्धान्ताः सन्ति, किन्तु बहु रहस्यपूर्णाः सिद्धान्ताः सन्ति, सरलया भाषया भगवता पराशरेण अत्र निरूपिताः सन्ति। कार्यकार्यस्य यत् कार्यं तत्कार्यस्यापि यः स्वयं तत्कार्यकार्यभूतो य ततश्च प्रणताः स्मतं। कारणं कारणस्यापि तस्य कारणकारणं तत्कारणानां हेतुं तं प्रणताः स्म परेश्वरं। कार्यकारणयोः सम्बन्धे एते सर्वेपि श्लोकाः गुम्फिताः सन्ति। अनेन स्पष्टता भवति यदत्र किं कार्यं किं च कारणं। कार्यं विना कारणं न भवति, कारणं विना कार्यं न भवति। एतयोः द्वयोः नित्यसम्बन्धः अस्ति। तद्वत् जीवात्मपरमात्मनोः अपि नित्यसम्बन्धः वर्तते। तत् प्रतिपादयितुमेव एते सर्वेपि श्लोकाः अत्र चिताः सन्ति। एवं च तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। तर्हि सा विद्याया विमुक्त इति प्रसिद्धं वाक्यं वर्तते। तत् प्रसिद्धं वाक्यम् उपनिषत्सु वर्तते, किन्तु पुराणेऽप्यस्ति। अत्र विष्णुमहापुराणे एतद् वाक्यम् अस्ति। तत्कर्म यन्न बन्धाय। अत्र उक्तं कर्म अर्थात् किं? तर्हि येन कर्मणा बन्धनं न भवेत् तत्कर्म कर्म अस्ति। अस्माभिः उच्यते व्यवहारे कर्मबन्धनं, किन्तु कर्मबन्धनं नाम तादृशानि कर्माणि कर्तव्यानि यैः कर्मभिः बन्धनं न भवेत्। तर्हि बन्धनात् कः मोचयति वा का मोचयति? तर्हि विद्या मोचयति। सा विद्या या विमुक्तये। सा विद्या विद्या अस्ति, या विद्या विमुक्तये अर्थात् मोक्षाय वर्तते। तद्वत् प्रसिद्धः श्लोकः वर्तमानकाले प्रायः बहवः जनाः जानन्ति, किन्तु विष्णुपुराणे प्रह्लादः वदति। अयं प्रसिद्धः श्लोकः। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। प्रह्लादः परमभागवतः अस्ति, भगवतः प्रियः भक्तः अस्ति। अतः सः भक्तः यत्किमपि वदति तत् प्रायः प्रसिद्धं भवति। महापुरुषाः यद् वदन्ति तस्य प्रचारप्रसारः अधिकः भवति। अस्माभिः सामान्यं वाक्यम् उच्यते चेत् तस्य विशिष्टवाक्यस्यापि प्रचारप्रसारः न भवति। महापुरुषाः सामान्यं वाक्यं निगदन्ति चेदपि तस्य वाक्यस्य प्रचारः भवति। तर्हि अयं प्रह्लादः भक्तप्रवरः अस्ति, अतः एतस्य अयं प्रसिद्धः श्लोकः सुप्रसिद्धः वर्तते। गायन्ति देवाः किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषासुरत्वम्। द्वितीय अंशे अयं तृतीयाध्याये 24तमः श्लोकः प्रसिद्धः अस्ति। अयं श्लोकः ज्ञानमेव परं ब्रह्म ज्ञानं बन्धाय चेष्यते ज्ञानात्मकमिदं विश्वं न ज्ञानाद् विद्यते परम्। अनेन श्लोकेन ज्ञानस्य महिमा अत्र गीतः वर्तते। यदा समस्तदेहेषु, बहु उत्तमः अयं श्लोकः। विष्णुपुराणस्य अध्ययनावसरे अयं श्लोकः सहसा एकवारमेव पठितः, किन्तु साक्षात् हृदि स्थिरतां प्राप्नोति। यदा समस्तदेहेषु पुमानेको व्यवस्थितः तथा तदा हि को भवान् सोऽहमित्येतद्विफलं वचः। सर्वेषु जीवेषु परमात्मा विराजते चेत् कः त्वं कः कोऽहम्
इत्यस्य प्रश्नस्य आवश्यकता एव न भवति। वयं सर्वेपि समाना इति अद्वैतवादः बहु उत्तमतया अत्र निरूपितः वर्तते इति अस्माभिः ज्ञातम्। प्रसिद्धः श्लोकः पुनः आगतः। न केवलं प्रसिद्धः श्लोकः अपितु प्रसिद्धौ श्लोकौ, न प्रसिद्धौ श्लोकौ अपितु प्रसिद्धाः श्लोकाः। अङ्गानि वेदाश्चत्वारो मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रं च विद्या ह्येताश्चतुर्दश आयुर्वेदो धनुर्वेदो गान्धर्वश्चैव ते त्रयः अर्थशास्त्रं चतुर्थं तु विद्या ह्यष्टादशैव ताः। विद्याविषये विविधानि मतानि सन्ति। एका एव विद्या वर्तते, तिस्रः विद्या, चतस्रः विद्या, चतुर्दश विद्या, अष्टादश विद्या, एवं प्रकारेण विद्याविषये विविधानि मतानि सन्ति। किन्तु अत्र विष्णुमहापुराणे चतुर्दश विद्याः सन्ति। उपवेदानां संयोजनं क्रियते चेत् अष्टादश विद्याः सन्ति। एतदपि अत्र निरूपितं वर्तते। तद्वत् प्रसिद्धायं श्लोकः पुनः अतिथिविषये कश्चिद् अभ्यागतः कश्चिद् अतिथि अस्माकं गृहं समायाति चेत् तस्मिन् समये अस्माकं दायित्वं किम्, अस्माकं कार्यं किं, तर्हि अत्र उक्तम् अतिथिर्यस्य भगनाशो गृहात् प्रतिनिवर्तते स दत्त्वा दुष्कृतं तस्मै पुण्यमादाय गच्छति। प्रसिद्धः अयं श्लोकः वर्तते। स्मृतिग्रन्थेषुपि अयं श्लोकः समुपलभ्यते। पुनश्च पुराणेषु एकं चरित्रं तादृशमस्ति यत् बहुषु पुराणेषु आगच्छति। तादृशमेकं चरित्रं नाम ययातिचरित्रं। तर्हि ययातिचरित्रे यावन्तः श्लोकाः सन्ति तेषु कतिपयश्लोकाः तादृशाः सन्ति ये समानरूपेण तेषु सर्वेषु स्थानेषु समुपलभ्यन्ते। यथा न जातु कामः कामानाम् उपभोगेन शाम्यति हविषा कृष्णवर्त्मेव भूय एवाभिवर्तते यत्पृथिव्यां व्रीह्यवं हिरण्यं पशवस्त्रियः एकस्यापि न पर्याप्तं तस्मात् तृष्णां परित्यजेत्। एवं प्रकारेण ययातिचरित्रे ये श्लोकाः सन्ति ते सर्वेपि श्लोकाः समानरूपेण सर्वत्र समुपलभ्यन्ते। तद्वत् त्रीणि लक्षाणि वर्षाणां द्विजमानुष्यसंज्ञया संस्थया षष्टि चैव सहस्राणि भविष्यत्येष वै कलिः। कलियुगस्य कति वर्षाणि सन्ति तस्मिन् सन्दर्भे विष्णुपुराणे एकः श्लोकः प्रदत्तः। इदानीं कश्चित् पौराणिकः छात्रः भवति वा संस्कृतछात्रः भवति चेत् सः जानाति यद् कलिकालस्य कति वर्षाणि सन्ति, किन्तु अत्र निर्दिष्टं वर्तते 3 लक्षाणि वर्षाणां द्विजमानुष्यसंज्ञा संस्थया, अर्थात् मनुष्यवर्षस्य गणना अत्र कृता वर्तते। यत्कृते 10 हायनेन तत् द्वापरे तच्च मासेन अहोरात्रेण तत्कलौ। कस्मिन् समये कस्मिन् युगे किं क्रियते, कियत् कालः वा कियान् कालः भवति परमात्मनः भजनावसरे परमात्मनः प्राप्तिः कर्तव्या चेत् तस्मिन् समये उक्तं। कृतयुगे 10 वर्षैः यत् कार्यं भवति त्रेतायां हायनेन तत् कार्यं भवति, तच्च द्वापरे तच्च मासेन तत् कार्यं भवति, एवं च अहोरात्रेण तत्कार्यं कलयुगे अर्थात् कलौ भवति इति अत्र निरूपितं। पुनश्च यदा भगवतः किं स्वरूपम् इति वक्तारः निरूपयन्ति प्रतिपादयन्ति तस्मिन् समये अयं श्लोकः प्रायः अस्माभिः श्रूयते। ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः ज्ञानवैराग्ययोश्चैव षण्णां भग इति रणा। षष्ठे अंशे 5मे अध्याये 74तमोऽयं श्लोकः वर्तते। उत्पत्तिं प्रलयं चैव भूतानामगतिं गतिं वेत्ति विद्यामविद्यां च सवाच्यो भगवान् इति। कः भगवान्? भगवत् शब्दस्य का व्याख्या, का परिभाषा बहु संक्षेपेण अत्र भवता पराशरेण प्रतिपादिता वर्तते। पुनः एकः प्रसिद्धः श्लोकः मन एव मनुष्याणां कारणं बन्धमोक्षयोः बन्धाय विषयासङ्गी मुक्त्यै निर्विषयं मनः। यदा अस्माकं मनः निर्विषयं भवति अर्थात् विषयरहितं भवति तस्मिन् समये साक्षात् मोक्षः समुपस्थितः वर्तते। एवं च अन्ते उपसंहाररूपेण अन्तिमस्य अंशस्य एकः श्लोकः अत्र उद्धृतः वर्तते। यस्मिन्न्यस्तमतिर्नयाति नरकं। छन्दसामपि अत्र वैविध्यमस्ति, तदत्र निरूपणस्य एकः आशयः भावः वर्तते। विष्णुमहापुराणे भागवतमहापुराणवत् गद्यमप्यस्ति पद्यमप्यस्ति। तर्हि अत्र शार्दूलविक्रीडित छन्दसि अर्थात् एकः श्लोकः अत्र निरूपितः वर्तते। कः भावः तस्य श्लोकस्य तत् किञ्चित् संक्षेपेण ज्ञात्वा अस्माभिः उपसंह्रियते। यस्मिन् न्यस्तमतिर्नयाति नरकं स्वर्गोऽपि यच्चिन्तने विघ्नो यत्र निवेशितात्ममनसे ब्रह्मोऽपि लोकोल्पकः मुक्तिं चेतसि यः स्थितो मलधियां पुंसां ददात्यव्ययः। किं चित्रं यदघं
प्रयाति विलयं तत्राच्युते कीर्तिते। षष्ठे अंशे अष्टमे अध्याये सप्तपञ्चाशत्तमः अयं श्लोकः। तर्हि इदानीम् अस्माकं पार्श्वे यद् विष्णुमहापुराणमस्ति तस्य विष्णुमहापुराणस्यापि अन्ते एतदेव कथनमस्ति यत् वृद्धावस्था आगच्छेत् तत्पूर्वं तव जिह्वायां भगवतः नाम आगच्छेत् तादृशः त्वया प्रयासः कर्तव्यः वर्तते। सर्वेषामपि जीवानाम् इदमेव एकं लक्ष्यं वर्तते यद् यथा कथमपि अस्माभिः भगवत्स्मरणं न त्याज्यम्। तर्हि पुराणशृङ्खलायां विष्णुमहापुराणविषये यः अवसरः अस्माभिः सम्प्राप्तः श्री सोमनाथ संस्कृतविश्वविद्यालयस्य धन्यवादः अस्माभिः कर्तव्यः भवति। कारणं विष्णुमहापुराणस्य संक्षेपेण परिचयः अस्माभिः अत्र प्रदत्तः। तदर्थं विष्णुमहापुराणस्य विद्याव्यासङ्गः सञ्जातः। अत्र भाषणावसरे काश्चन त्रुटयः अपि स्युः, किन्तु पुराणस्यापि इदं कथनमस्ति, विदुषामपि इयम् एका दृष्टिः भवति। एवञ्च भवन्तः सर्वेपि श्रोतारः उदारमूर्तयः सन्ति इति कृत्वा गुणानेव द्रक्ष्यन्ति न तु दोषान् इति धिया द्वाभ्यां श्लोकाभ्याम् एतस्य महापुराणस्य यः परिचयः अत्र संक्षेपेण प्रदत्तः सः परिचयः अस्माभिः भगवतः श्री सोमनाथस्य चरणयोः समर्प्यते। कुलपतिवर्याणां, कुलसचिववर्याणाम् एवञ्च विश्वविद्यालयस्य सर्वेषामपि महानुभावानां कार्तज्ञं विनिवेद्य एतेषां सर्वेषां प्रति सर्वेषां महानुभावानां स्मरणं कृत्वा तान् सर्वान् प्रति कार्तज्ञं विनिवेद्य द्वाभ्यां श्लोकाभ्याम् उपसंह्रियते। उपसंहारः। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलं। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।